ॐ श्री सद्गुरवे नमः गुरु अष्टकं शरीरं स्वरूपं तथा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेलग्नम् गुरोरं किं ततत् किं ततत् किं तत कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धिजातम् मनश्चेदलग्नं गुरोरङ्ग पद्मे ततत् किं ततत् किं ततत् किं ततत् किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेल्लत्नं गुरोरङ्कृपत्मेत किं तद किं तत किं तत कि विदेशेषु मान्य स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेल्लत्नं गुरोरङ् ृपत्मे तत किं तत किं तत किं तत कि क्षमामण्डले भूपभोपालवृन्दै सदा सेवितं यस्य पादारविन्दम् मनश्चेदलग्नं गुरोरङ्पत्मेत किं तत किं तत किं तत किम् यशो मे गदं दिक्षुदानप्रतापा जगद्वस्तु सर्वं करे यत्प्रसादा मनश्चेलग्नं गुरोरङ्घ्रिपत्मे तत किं तत किं तत किं तत किं न भोगेन योगेन न कान्दामुखेनैव वित्तेषु चित्तम् मनश्चेल्लग्नं गुरोरङ्कृपत्मेतं तदं तदं तदरण्येन वासस्य गेहेन कार्ये न देहे मनोवर्तते मे त्वनघ्ये मनश्चेल्लग्नं गुरोरङ्कृपत्नेतत् किं तत् किं तदत् किं तत् किं गुरोरष्टदं यः पठेत् यतिर्भूपतिर्ब्रह्मचारी च